पितृस्तुती स्तोत्र अर्चितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथा अन्येषां तन्नमस्यामि कामदान् मन्वादीनां च नेतारा सूर्यचन्द्रामसोस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युददावपि नक्षत्राणां ग्रहाणां च वायुरग्निर्नभस्तथा द्यावा पृथिव्यश्च तथा नमस्यामि कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तषु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोऽहं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणां तेभ्योऽखिलेभ्यो योगिभ्यां पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः।